इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। अग्रिमचरणीय मतदानाय नेतारः जनान् भाषणैः आकर्षयन्तः सन्ति। भाजपादलनेता नरेन्द्र मोदी अद्य मदुरै गमिष्यति नैर्वाचनिक सभां सम्बोधयितुम्। जीएसटी इति करसंग्रह प्रणाल्या करसंग्रहणे कीर्तिमान् स्थापितः। अपि च टेनिस क्रीडायां पूर्वविजेता एश बार्टी मियामी ओपन क्रीडायाः अन्तिमचक्रे प्रविष्टः। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः एकता भावनया युध्यते। भवन्तः अपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। यावन्न औषधं तावन् सावधानता। अथ वार्ताः विस्तरेण। विधानसभा निर्वाचनस्य द्वितीय चरणे ह्यः पश्चिमबंगालराज्ये 80%, असमराज्ये तु 73%, मतदानं शान्तिपूर्णरीत्या अभवत्। निर्वाचनायोगेन च निष्पक्षमतदानाय नैकविधाः उपायाः विहिताः आसन्। प्रत्येकस्मिन् मतदानकेन्द्रे वीवीपैट इति उपकरणस्य अपि व्यवस्था आसीत्, येन निर्वाचनस्य पारदर्शिता संरक्षिता स्यात्। अनयोः राज्ययोः द्वितीयचरणीय मतदानेषु ममता बैनर्जी, अमिनुल हकः, शुभेन्दु अधिकारी, पीयूष हजारिका, हुमायू कबीरः, सोहुम चक्रवर्ती, अशोक डिण्डादयः क्रीडकाः अभिनेतारः नेतारश्च निर्वाचनाय संघर्षशीलाः आसन्। सहैव तृतीयचरणाय प्रचाराभियानं तीव्रतां भजते। ह्यः प्रचाराय भाषमाणेन भाजपादलनेत्रा नरेन्द्रमोदिना निगदितं यत् बंगालराज्ये भाजपादलस्य विजयः सुनिश्चितः अस्ति इति। प्रचाराभियाने वरिष्ठ भाजपादलनेता अमितशाहः अद्य पश्चिमबंगालं गमिष्यति, ममता बैनर्जी च अलीपुरद्वार इति क्षेत्रे सभां सम्बोधयिष्यति। तृतीय चतुर्थचरणयोः मतदानाय प्रचाराभियानं तीव्रतमायां स्थितौ अस्ति। असमराज्ये प्रथम द्वितीय चरणयोः मतदानानन्तरं तृतीय चरणीय मतदानेषु नेतृणां ध्यानाकृष्टः अस्ति। अन्तिमचरणीय मतदानं 44 क्षेत्रेभ्यः अस्य मासस्य 6 तालिकायां भविता, यत्र जेपी नड्डा, रंजीतकुमारः, नरेन्द्रसिंहतोमरः, सर्वानन्दसोनोवालः, हिमन्तविश्वशर्मादयः नेतारः जनान् सम्बोधयिष्यन्ति। अद्य मदुरै क्षेत्रे वरिष्ठ भाजपादलनेता नरेन्द्रमोदी एकां नैर्वाचनिक सभां सम्बोधयिष्यति। द्वितीयोऽयम् अवसरः प्रचाराय प्रधानमन्त्रिणः तमिलनाडुराज्यगमनस्य। तत्रत्य मुख्यमन्त्री पलानीसामी, उपमुख्यमन्त्री ओ पनीरसेल्वम च एनडीए इति घट्टस्य प्रतिनिधित्वेन तत्र स्थास्यतः। नरेन्द्रमोदी मीनाक्षी सुन्दरेश्वरर मन्दिरमपि गमिष्यति दर्शनार्थं, यत्र हि सः पारम्परिक धौतवस्त्रादियुतः भविष्यति। 75,6,00,000,000 कोविड सूच्यौषधानि जनेभ्यः दत्तानि। स्वास्थ्यमन्त्रालयेन उक्तं यत् एकस्मिन्नेव दिने 47,17,000,000 सूच्यौषधानि प्रदत्तानि। एषु 4,00,000,000+ जनाः 45 वर्षाधिकवयीयाः आसन्। पश्चिमी रेलवे विभागेन संसूचितं यत् मुम्बई अहमदाबादयोर्मध्ये चलायमानं तेजस एक्सप्रेस इत्याख्यं रेलयानं एकमासाय स्थगितं जातम्। निर्णयोऽयं वरिवर्धमानानां कोरोना प्रकरणानां कारणत्वेन गृहीतः। केन्द्रीय राजमार्ग परिवहन मन्त्री नितिन गडकरी उक्तवान् यत् विगते वित्तसत्रे भारतेन सर्वाधिक राजमार्गाणां निर्माणं कृतम्। तेनोक्तं यत् एकस्मिन्नेव दिने 37 किलोमीटरात्मकं मार्गनिर्माणं विहितम् इति वार्ताः।